सुपण्डेहे रक्षणकार्यम्। एकदा सुपण्डी एकस्य आपणिकस्य कृते आपणरक्षणकार्यं कुर्वन् आसीत्। सुपण्डी आपणे चौर्यम् अभवत्, चोरस्य शब्दं न श्रुतवान् वा? श्रुतवान् आर्य। तर्हि किमर्थं किमपि न कृतवान्? कृतवान् आर्य, किन्तु चोरः असत्यं कथयित्वा मां वञ्चितवान्। अरे किं वदसि त्वं, सम्यक् वदतु। शब्दं श्रुत्वा तत्र कः कोऽपि अस्ति वा इति अहं पृष्टवान्। सः तु अत्र कोऽपि न इति उत्तरं दत्तवान्। अतः अहमपि विश्वास्य पुनः सुप्तवान् आर्य।